ओम श्री गणेशाय नमः। अथ श्री महाकाल शनि मृत्युंजय स्तोत्र। अथ ध्यानम्। नीलाद्रिशोभाञ्चित दिव्यमूर्तिः खड्गी त्रिदण्डी शरचापहस्तः शम्भुर्महाकाल शनिः पुरारिः जयत्यशेषासुरनाशकारी विनियोगः। ओम अस्य श्री महाकाल शनि मृत्युंजय स्तोत्र मंत्रस्य पिप्पलादिर्षिरनुष्टुप् छन्दो महाकाल शनिर्देवता शं बीजमायसो शक्तिः कालपुरुषायेति कीलकम् ममा कालापमृत्युनिवारणार्थे पाठे विनियोगः। ओम महाकाल शनि मृत्युंजयाय नमः। नीलाद्रिशोभाञ्चित दिव्यमूर्तिः खड्गोत्रिदण्डे शरचापहस्तः शम्भुर्महाकाल शनिः पुरारिः जयत्यशेषासुरनाशकारी मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्दितां पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारकम् अल्पमृत्यो विनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं तव मूर्ति प्रभेदस्य महाकालस्य साम्प्रतं शनेर्मृत्युञ्जय स्तोत्रं ब्रूहि मे नेत्रजन्मनः अकाल मृत्युहरणम् अपमृत्यु निवारणम् शनि मंत्र प्रभेदाय तैर्युक्तं यत्स्तवं शुभं प्रतिनाम चतुर्यन्तं नमोन्तं मनुनायुतं श्रीशंकर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जय स्तोत्रं प्रवक्ष्यामि तवाधुना सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकरणं आयुर्वृद्धिकरं नृणां यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वयतन्त्रेषु तच्छृणुस्व महेश्वरी ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् महोग्रं मूर्ध्नि विन्यस्य मुखे वैवस्वतं न्यसेत् गले तु विन्यसेन् मन्दं बाह्वोर्महाग्रं न्यसेत् हृदीं न्यसेन्महाकालं गुह्ये कृशतनुं न्यसेत् जान्वों तोडुचरं न्यस्य पादयोस्तु शनैश्चरम् एवं न्यासविधि कृत्वा पश्चात् कालात्मनः शनेः न्यासं ध्यानं प्रवक्ष्यामि तनौ शार्वा पठेन्नरः कल्पादियुगभेदाश्च कराङ्गन्यासरूपिणः कालात्मनो न्यसेद्गात्रे मृत्युञ्जय नमोऽस्तु ते मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः भावयेत् प्रभवाद्यब्दान् शीर्षे कालजिते नमः नमस्ते नित्यसेव्याय विन्यसेदयने ब्रुवो सौरगे च नमस्तेस्तु गण्डयोर्विन्यसेत्तदून् श्रावणं भागेत् दक्षिणोर्नमः कृष्णनिभाय च महोग्राय नमो भाद्रं तथा श्रवणयोर्न्यसेत् नमो वैदुर्निरीक्ष्याय चाश्विनं विन्यसेन्मुखे नमो नीलमयूखाय ग्रीवायां कार्तिकं न्यसेत् मार्गशीर्षन्यसेद् बाह्वोर्महारौद्राय ते नमः ऊर्ध्वलोकनिवासाय पौषं तु हृदये न्यसेत् नमः कालप्रबोधाय माघं वै चोदरे न्यसेत् मन्दगाय नमो मेढे न्यसेद्वार्फाल्गुनं तथा ऊर्वोन्यसेच्चैत्रमासं नमः शिवोष्वभावश्च वैशाखं विन्यसेन्ज्वान्वोर्नमः संवर्तकाय च जङ्घयोर्भावये ज्येष्ठं भैरवाय नमस्तथा आषाढं पाद्योश्चैव शनगे च नमस्तथा
कृष्णपक्षं च क्रूराय नमः आपादमस्तके न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च नयसेन्मूलं पादयोश्च ग्रहाय शनगे नमः नमः सर्वजिते चैव तोयं सर्वाङ्गुलौ न्यसेत् न्यसेद्गुल्फद्वगे विश्वं नमः शुष्कतराय च विष्णुभं भावगे जङ्घो भगे शिष्टतमायते जानोद्वये धनिष्ठां च न्यसेत् कृष्णरुचे नमः ऊरोद्वये वरुणार्न्यसेत् कालभृते नमः पूर्वभाद्रं न्यसेन्मेढे जटाजूटधराय च पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा रेवतीं च न्यसेन्नाभो नमो मन्दचराय च गर्भदेशे न्यसेद्दस्त्रं नमः श्यामतराय च नमो भोगिस्त्रजे नित्यं यमं स्तनयुगे न्यसेत्कृत्तिकां हृदये नमस्तौलप्रियाय च रोहिणीं भावगे धस्ते नमस्ते खड्गधारिणे मृगम्ने सद्वामहस्ते त्रिदण्डोल्लसिताय च कक्षोर्ध्वभावगे द्रौद्रं नमो वै बाणधारिणे पुनर्वसो मूर्धौ नमो वै चापधारिणे तिष्यं न्यसेद्दक्षबाहौ नमस्ते हरमन्यवे सार्पं न्यसेद्वामबाहौ चोग्रचापायते नमः मघाम्बिभावगेत् कण्ठे नमस्ते भस्मधारिणे मुखे न्यसेद्भगश्च नमः क्रूरग्रहाय च भावयेद्दक्षिणासायाम् अर्यमाणश्च योगिने भावयेद्वामनासायां हस्तर्क्ष्यं धारिणे नमः त्वाष्ट्रं न्यसेद्दक्षकर्णे कृसन्रान्न प्रियायते स्वातिं न्यसेद्वामकर्णे नमो ब्रह्ममयायते विशाखां च दक्षनेत्रे नमस्ते ज्ञानदृष्टये मैत्रं न्यसेद्वामनेत्रे नमोऽन्धलोचनायते शाक्रं न्यसेच्च शिरसि नमः संवर्तकाय च विष्कुम्भं भावगेच्छीर्षे सन्धौ कालायते नमः प्रीतियोगं भ्रुवोः सन्धौ महामन्दं नमोऽस्तु ते नेत्रयोः सन्धा वायुस्मद्योगं भीष्मायते नमः सौभाग्यं भावयेन्नासा सन्धौ फलाशनाय च शोभनं भावयेत् कर्णे सन्धौ पिण्यात्मने नमः नमः कृष्णयातिगण्डं हनुसन्धौ विभावयेत् नमो निर्मांसदेहाय सुकर्माणं शिरोधरे धृतिं न्यसेद्दक्षबाहौ पृष्ठे छायासुताय च तन्मूलसन्धौ शूलं च न्यसेदुग्रायते नमः तत्कूर्परे न्यसेद्गण्डे नित्यानन्दायते नमः वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत् ध्रुवं तदङ्गुलीमूलसन्धौ कृष्णायते नमः व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च हर्षणं तन्मूलसन्धौ भूतसन्तापिने नमः तत्कूर्परे न्यसेद्वज्रं सानन्दाय नमोऽस्तु ते सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः व्यतिपातं काराग्रेषु न्यसेत्कालकृते नमः वरीयांसं दक्षपार्श्व सन्धौ कालात्मने नमः परिघं भावयेद्वाम पार्श्वसन्धौ नमोऽस्तु ते न्यसेदक्षोद्रुसन्धौ च शिवं वैकालसाक्षिणे तज्जानं भावयेत् सिद्धिं महादेहायते नमः साध्यं न्यसेच्च तद्गुल्फ सन्धौ घोरायते नमः न्यसेत्तदङ्गुलीसन्धौ शुभं रौद्रायते नमः न्यसेद्वामारुसन्धौ च शुक्लकालविदे नमः ब्रह्मयोगं च तज्जानो न्यसेत्तद्योगिने नमः ऐन्द्रं तद्गुल्फसन्धौ च योगाधीशायते नमः न्यसेत्तदङ्गुलीसन्धौ नमो भव्याय वैद्रिते चर्मणि भवकर्णं भावयेद्जने नमः बालवं भावयेद्रक्ते संहारक नमोऽस्तु ते कौलवं भावयेद्रस्नि नमस्ते सर्वभक्षिणे तैत्तिलं भावये नमसि आसमान् सप्रियायते गरं न्यसेद्वपायां च सर्वग्रासायते नमः न्यसेद्वणिजं मज्जायां सर्वान्तक नमोऽस्तु ते
वीर्ये विभावये दृष्टिं नमोऽन्यमन्युग्रतेजसे रुद्रमित्र पितृवसु वारिण्येताश्च पञ्च च मुहूर्ताश्च दक्षपाद नखेषु भावये नमः खगेशाय च खस्थाय खेचराय स्वरूपिणे पुरुहूत शतमखे विश्ववेधो विधुस्तथा मुहूर्ताश्च वामपाद नखेषु भावये नमः सत्यव्रताय सत्याय नित्यसत्याय ते नमः सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते वह्निनक्तं चरश्चैव वरुणार्य मनोयनकान् मुहूर्ताश्च दक्षहस्त नखेषु भावये नमः लग्नोदयाय दीर्घाय मार्गिणे दक्षदृष्टये वक्राय चातिक्रूराय नमस्ते वामदृष्टये वामहस्तनखेष्वन्त्य वर्णेशाय नमोऽस्तु ते गिरिशार्णी बुध्न्यपूषाज पस्पद्रश्चाश्च भावयेत् राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते चियमाग्नि चान्द्रिदितिवज विधातृश्च विभावयेत् ऊर्ध्वहस्त दक्षनखेस् त्वत्यकालाय ते नमः तुलोच्चस्थाय सौम्याय नक्रकुम्भग्रहाय च समीरत्वस्तजीवाश्च विष्णुतिग्मधृतिन्यसेत् ऊर्ध्ववामहस्तनखे शून्यग्रहनिवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च रविवारं ललाटे च न्यसेत् भीमदृशे नमः सोमवारं न्यसेदास्ये नमो मृतप्रियाय च भौमवारं न्यसेत्वास्ते नमो ब्रह्मस्वरूपिणे मेढ्रं न्यसेत् सोमवारं नमो जीवस्वरूपिणे वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे भृगुवारं मलद्वारे नमः प्रलयकारिणे पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते घटिका निषेत् केशेषु नमस्ते सूक्ष्मरूपिणे कालरूपिन्नमस्तेस्तु सर्वपापप्रणाशकः त्रिपुरस्य वदार्थाय शम्भुजाताय ते नमः नमः कालशरीराय कालानून्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादि महाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दातारं सर्वभव्यानां भक्तानामभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं अकालमृत्युहरणमपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दुर्निरीक्ष्य स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालस्य वशगाः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवतां चण्डीशो रुद्रडाकिन्याक्रान्तं चण्डीश उच्यते विद्युदाक्कलितो नद्यां समारूढो रसाधिपः चण्डीश शुकसंयुक्तो जिह्वया ललितः पुनः शतजास्तमसि शोभि स्थिरात्मा विद्युतायुतः नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः यः पठे शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्योर्भयं नैव शतवर्षावधिप्रिये ज्वराः सर्वे विनश्यन्ति
दद्रु विस्फोटकच्छुकाः दिवासौरिं स्मरेत्रात्रौ महाकालं यजन पठेत् जन्मर्क्षे च यदा शौरिर् जपेदेतस्सहस्रकं वेदगैवामवेधे वा जपेदर्धसहस्रकं द्वितीये द्वादशे मन्दे तनौ वाचाष्टमेऽपि वा तद्दद्राशौ भवेद्यावत् पठेत्तावद्दिनावधि चतुर्थे दशमे वापि सप्तमे नौ पञ्चमे गोचरे जन्मलग्नेशे दशाश्वन्तर्दशासु च गुरुलाघवाज्ञेनेन पठेदावृत्तिसङ्ख्यया शतमेकं त्रयमुवाथ शतयुग्मं कदाचन आपदस्तस्य नश्यन्ति पापानि च जयं भवेत् महाकाललये पीठे यत्तवास्जलसन्निधौ पुण्यक्षेत्रे त्वमूले तैलकुम्भाग्रतो गृहे नियमेनेक्तभोक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं परं स्वस्त्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधां कालक्रमेण कथितं न्यासक्रमसमन्वितं प्रातःकाले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं नाग्नितो न जलाद्वायोर्देशे देशान्तरेऽथवा नाकाले मरणं तेषां नापमृत्यो भयं भवेत् आयुर्वर्षशतं साग्रं भवन्ति चिरजीविनः नातः परतरं स्तोत्रं शनितुष्टिकरं महत् शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मानो हतं कथनीयं महादेवी नैवा भक्तस्य कश्चित्। ॐ महाकाल शनि मृत्युञ्जयाय नमः। नीलाद्रिशोभाञ्चितदिव्यमूर्तिः खड्गोत्रिदण्डे शरचापहस्तः शम्भुर्महाकाल शनिः पुरारिर्जयत्यशेषासुरनाशकारी मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्दितां पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारकम् अल्पमृत्यो विनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं तव मूर्तिप्रभेदस्य महाकालस्य साम्प्रतं शनेर्मृत्युञ्जयस्तोत्रं ब्रूहि मे नेत्रजन्मनः अकालमृत्युहरणम् अपमृत्युनिवारणं शनिमन्त्रप्रभेदाये तैर्युक्तं यत्स्तवं शुभं प्रतिनाम चतुर्यन्तं नमोऽन्तं मनुनायुतां श्रीशङ्कर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जयस्तोत्रं प्रवक्ष्यामि तवाधुना सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकरणं आयुर्वृद्धिकरं नृणां यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वयतन्त्रेषु तच्छृणुस्व महेश्वरी ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् महोग्रं मूर्ध्नि विन्यस्य मुखे वैवस्वतं न्यसेत् गले तु विन्यसेन् मन्दां बाह्वोर्मह अग्रं न्यसेत् हृदि न्यसेन्महाकालं गुह्ये कृशतनुं न्यसेत् जान्वों तोडुचरं न्यस्य पादयोस्तु शनैश्चरम् एवं न्यासविधि कृत्वा पश्चात्कालात्मनः शनेः न्यासं ध्यानं प्रवक्ष्यामि तनौ शार्वा पठेन्नरः कल्पादियुगभेदाश्च कराङ्गन्यासरूपिणः कालात्मनो न्यसेर्गात्रे मृत्युञ्जय नमोऽस्तु ते मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः भावयेत् प्रभवाद्यब्दान् शीर्षे कालजिते नमः नमस्ते नित्यसेव्याय विन्यसेदयने ब्रुवो सौरगे च नमस्तेस्तु गण्डयोर्विन्यसेत्तदून् श्रावणं भागे दक्षिणोर्नमः कृष्णनिभाय च
महोग्राय नमो भाद्रं तथा श्रवणयोर्न्यसेत् नमो वै दुर्निरीक्ष्याय चाश्विनं विन्यसेन्मुखे नमो नीलमयूखाय ग्रीवायां कार्तिकं न्यसेत् मार्गशीर्षन्यसेद् बाह्वोर्महारौद्राय ते नमः ऊर्ध्वलोकनिवासाय पौषं तु हृदये न्यसेत् नमः कालप्रबोधाय माघं वै चोदरे न्यसेत् मन्दगाय नमो मेढे न्यसेद्वार्फाल्गुनं तथा ऊर्वोन्यसेच्चैत्रमासं नमः शिवोष्वभावश्च वैशाखं विन्यसेन्ज्वान्वोर्नमः संवर्तकाय च जङ्घयोर्भावये ज्येष्ठं भैरवाय नमस्तथा आषाढं पाद्योश्चैव शनगे च नमस्तथा कृष्णपक्षं च क्रूराय नमः आपादमस्तके न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च नयसेन्मूलं पादयोश्च ग्रहाय शनगे नमः नमः सर्वजिते चैव तोयं सर्वाङ्गुलौ न्यसेत् न्यसेद्गुल्फद्वगे विश्वं नमः शुष्कतराय च विष्णुभं भावगे जङ्घो भगे शिष्टतमायते जानुद्वये धनिष्ठां च न्यसेत् कृष्णरुचे नमः ऊरोद्वये वरुणार्न्यसेत् कालभृते नमः पूर्वभाद्रं न्यसेन्मेढे जटाजूटधराय च पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा रेवतीं च न्यसेन्नाभो नमो मन्दचराय च गर्भदेशे न्यसेद्दस्त्रं नमः श्यामतराय च नमो भोगिस्त्रजे नित्यं यमं स्तनयुगे न्यसेत् न्यसेत्कृत्तिकां हृदये नमस्तौलप्रियाय च रोहिणीं भावगे धस्ते नमस्ते खड्गधारिणे मृगं निसद्वामहस्ते त्रिदण्डोल्लसिताय च दक्षोर्ध्वभावगे द्रौद्रं नमो वै बाणधारिणे पुनर्वसो मूर्धौ नमो वै चापधारिणे तिष्यं न्यसेद्दक्षबाहौ नमस्ते हरमन्यवे सार्पं न्यसेद्वामबाहौ चोग्रचापायते नमः मघां विभावयेत् कण्ठे नमस्ते भस्मधारिणे मुखे न्यसेद्भगश्च नमः क्रूरग्रहाय च भावयेद्दक्षिणासायाम् अर्यमाणश्च योगिने भावयेद्वामनासायां हस्तर्क्ष्यं धारिणे नमः त्वाष्ट्रं न्यसेद्दक्षकर्णे कृसन्रान्न प्रियायते स्वातिं न्यसेद्वामकर्णे नमो ब्रह्ममयायते विशाखां च दक्षनेत्रे नमस्ते ज्ञानदृष्टये मैत्रं न्यसेद्वामनेत्रे नमोऽन्धलोचनायते शाक्रं न्यसेच्च शिरसि नमः संवर्तकाय च विष्कुम्भं भावयेच्छीर्षे सन्धौ कालायते नमः प्रीतियोगं भ्रुवोः सन्धौ महामन्दव नमोऽस्तु ते नेत्रयोः सन्धा वायुस्मद्योगं भीष्मायते नमः सौभाग्यं भावयेन्नासा सन्धौ फलाशनाय च शोभनं भावयेत् कर्णे सन्धौ पिण्यात्मने नमः नमः कृष्णयातिगण्डं हनुसन्धौ विभावयेत् नमो निर्मांसदेहाय सुकर्माणं शिरोधरे धृतिं न्यसेद्दक्षबाहौ पृष्ठे छायासुताय च तनमूलसन्धौ शूलं च न्यसेदुग्रायते नमः तत्कूर्परे न्यसेद्गण्डे नित्यानन्दायते नमः वृद्धिं तन्मणिवन्दे च कालज्ञाय नमो न्यसेत् ध्रुवं तदङ्गुलीमूलसन्धौ कृष्णायते नमः व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च हर्षणं तन्मूलसन्धौ बुतसन्तापिने नमः तत्कूर्परे न्यसेद्वज्रं सानन्दाय नमोऽस्तु ते सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः व्यतिपातं काराग्रेषु न्यसेत्कालकृते नमः वरीयांसं दक्षपार्श्व सन्धौ कालात्मने नमः परिघं भावयेद्वाम पार्श्वसन्धौ नमोऽस्तु ते न्यसेदक्षोद्रुसन्धौ च शिवं वैकालसाक्षिणे तज्जानं भावयेत् सिद्धिं महादेहाय ते नमः
साध्यं न्यसेच्च तद्गुल्फ सन्धौ घोरायते नमः न्यसेत् तदङ्गुली सन्धौ शुभं रौद्रायते नमः न्यसेद्वामारु सन्धौ च शुक्लकालविदे नमः ब्रह्मयोगं च तज्जानो न्यसेत् तद्योगिने नमः ऐन्द्रं तद्गुल्फसन्धौ च योगाधीशायते नमः न्यसेत् तदङ्गुली सन्धौ नमो भव्याय वैद्रिति चर्मणि भवकर्णं भावयेद्जने नमः बालवं भावयेद्रक्ते संहारक नमोस्तुते कौलवं भावयेद्रस्नि नमस्ते सर्वभक्षिणे तैत्तिलं भावये नमसि आसमान सप्रियायते गरम न्यसेद्वपायां च सर्वग्रासायते नमः न्यसेद्वणिजं मज्जायां सर्वान्तक नमोस्तुते वीर्ये विभावये द्विष्टिं नमोऽन्यमन्युग्रतेजसे रुद्रमित्र पितृवसु वारिण्येताश्च पञ्च च मुहूर्ताश्च दक्षपाद नखेषु भावये नमः खगेशाय च खस्थाय खेचराय स्वरूपिणे पुरुहूत शतमखे विश्ववेधो विधुस्तथा मुहूर्ताश्च वामपाद नखेषु भावये नमः सत्यव्रताय सत्याय नित्यसत्याय ते नमः सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोस्तुते वह्निनक्तं चरश्चैव वरुणार्य मनोयनकान् मुहूर्ताश्च दक्षहस्त नखेषु भावये नमः लग्नोदयाय दीर्घाय मार्गिणे दक्षदृष्टये वक्राय चातिक्रूराय नमस्ते वामदृष्टये वामहस्तनखेष्वन्त्य वर्णेशाय नमोस्तुते गिरिशार्णी बुध्न्यपूषाज अस्पदृश्चाश्च भावयेत् राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोस्तुते चियमाग्नि चान्द्रिदितिवज विधातृश्च विभावयेत् ऊर्ध्वहस्त दक्षनखेस् त्वत्यकालाय ते नमः तुलोच्चस्थाय सौम्याय नक्रकुम्भग्रहाय च समीरत्वस्तजीवाश्च विष्णुतिग्मधृतिन्यसेत् ऊर्ध्ववामहस्तनखे शून्यग्रहनिवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च रविवारं ललाटे च न्यसेत् भीमदृशे नमः सोमवारं न्यसेदास्ये नमो मृतप्रियाय च भौमवारं न्यसेत्वास्ते नमो ब्रह्मस्वरूपिणे मेढ्रं न्यसेत् सोमवारं नमो जीवस्वरूपिणे वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे भृगुवारं मलद्वारे नमः प्रलयकारिणे पादयोः शनिवारं च निर्मांसाय नमोस्तुते घटिका निषेध केशेषु नमस्ते सूक्ष्मरूपिणे कालरूपिन्नमस्तेस्तु सर्वपापप्रणाशकः त्रिपुरस्य वदार्थायं शम्भुजाताय ते नमः नमः कालशरीराय कालानून्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादि महाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दातारं सर्वभव्यानां भक्तानामभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं अकालमृत्युहरणमपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दुर्निरीक्ष्य स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं
कालस्य वशगाः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्माग्रहदेवता चण्डीशो रुद्रडाकिन्याक्रान्तं चण्डीश उच्यते विद्युदाक्कलितो नद्यां समारूढो रसाधिपः चण्डीश शुकसंयुक्तो जिह्वया ललितः पुनः शतजास्तमसि शोभि स्थिरात्मा विद्युतायुतः नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः यः पठे शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्योर्भयं नैव शतवर्षावधिप्रिये ज्वराः सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुकाः दिवासौरिं स्मरेत्रात्रौ महाकालं यजन पठेत् जन्मर्क्षे च यदा शौरिर्जपेदेतत्सहस्रकं वेदगे वामवेदे वा जपेदर्धसहस्रकं द्वितीये द्वादशे मन्दे तनौ वाचाष्टमेऽपि वा तद्दद्राशौ भवेद्यावत् पठेत्तावद्दिनावधि चतुर्थे दशमे वापि सप्तमे नौ पञ्चमे गोचरे जन्मलग्नेशे दशाश्वन्तर्दशासु च गुरुलाघवाज्ञेनेन पठेदावृत्तिसङ्ख्यया शतमेकं त्रयमुवाथ शतयुग्मं कदाचन आपदस्तस्य नश्यन्ति पापानि च जयं भवेत् महाकाललये पीठे यत्तवास्जलसन्निधौ पुण्यक्षेत्रे त्वमूले तैलकुम्भाग्रतो गृहे नियमेनेक्तभोक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं परं स्वस्त्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधां कालक्रमेण कथितं न्यासक्रमसमन्वितं प्रातः काले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं नाग्नितो न जलाद्वायोर्देशे देशान्तरेऽथवा नाकाले मरणं तेषां नापमृत्यो भयं भवेत् आयुर्वर्षशतं साग्रं भवन्ति चिरजीविनः नातः परतरं स्तोत्रं शनितुष्टिकरं महत् शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मानो हतं कथनीयं महादेवी नैवा भक्तस्य कश्चित्। ॐ महाकाल शनि मृत्युञ्जयाय नमः। नीलाद्रिशोभाञ्चितदिव्यमूर्तिः खड्गोत्रिदण्डे शरचापहस्तः शम्भुर्महाकाल शनिः पुरारिर्जयत्यशेषासुरनाशकारी मेरुपृष्ठे समासीनां सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्दितां पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारकम् अल्पमृत्यो विनाशाय यत्त्वया पूर्वसूचितां तदेव त्वं महाबाहो लोकानां हितकारकं तव मूर्तिप्रभेदस्य महाकालस्य साम्प्रतं शनिर्मृत्युञ्जयस्तोत्रं ब्रूहि मे नेत्रजन्मनः अकालमृत्युहरणम् अपमृत्युनिवारणं शनिमन्त्रप्रभेदाये तैर्युक्तं यत्स्तवं शुभं प्रतिनाम चतुर्यन्तं नमोऽन्तं मनुनायुतां श्रीशङ्कर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जयस्तोत्रं प्रवक्ष्यामि तवाधुना सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकरणम् आयुर्वृद्धिकरं नृणां यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वयतन्त्रेषु तच्छृणुस्व महेश्वरी ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् महोग्रं मूर्ध्निविन्यस्य मुखे वैवस्वतं न्यसेत् गले तु विन्यसेन् मन्दां बाह्वोर्महाग्रं न्यसेत् हृदयं न्यसेन्महाकालं
गुह्ये कृशतनुम्न्यसेत् जान्वों तोडुचरम्यस्य पादयोस्तु शनैश्चरम् एवं न्यासविधि कृत्वा पश्चात्कालात्मनः शनेः न्यासं ध्यानं प्रवक्ष्यामि तनौ शार्वा पठेन्नरः कल्पादियुगभेदाश्च कराङ्गन्यासरूपिणः कालात्मनो न्यसेद्गात्रे मृत्युञ्जय नमोऽस्तु ते मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः भावयेत् प्रभवाद्यब्दान् शीर्षे कालजिते नमः नमस्ते नित्यसेव्याय विन्यसेदयने ब्रुवो सौरगे च नमस्तेस्तु गण्डयोर्विन्यसेत्तदून् श्रावणं भागेत् दक्षिणोर्नमः कृष्णनिभाय च महोग्राय नमो भाद्रं तथा श्रवणयोर्न्यसेत् नमो वै दुर्निरीक्ष्याय चाश्विनं विन्यसेन्मुखे नमो नीलमयूखाय ग्रीवायां कार्तिकं न्यसेत् मार्गशीर्षन्यसेद्बाह्वोर्महारौद्राय ते नमः ऊर्ध्वलोकनिवासाय पौषं तु हृदये न्यसेत् नमः कालप्रबोधाय माघं वै चोदरे न्यसेत् मन्दगाय नमो मेढे न्यसेद्वार्फाल्गुनं तथा ऊर्वोन्यसेच्चैत्रमासं नमः शिवोऽश्वभावश्च वैशाखं विन्यसेन्जान्वोर्नमः संवर्तकाय च जङ्घयोर्भावये ज्येष्ठं भैरवाय नमस्तथा आषाढं पाद्योश्चैव शनगे च नमस्तथा कृष्णपक्षं च क्रूराय नमः आपादमस्तके न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च नयसेन्मूलं पादयोश्च ग्रहाय शनगे नमः नमः सर्वजिते चैव तोयं सर्वाङ्गुलौ न्यसेत् न्यसेद्गुल्फद्वगे विश्वं नमः शुष्कतराय च विष्णुभं भावगे जङ्घो भगे शिष्टतमाय ते जानोद्वये धनिष्ठां च न्यसेत् कृष्णरुचे नमः ऊरोद्वये वरुणार्न्यसेत् कालभृते नमः पूर्वभाद्रं न्यसेन्मेढे जटाजूटधराय च पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा रेवतीं च न्यसेन्नाभो नमो मन्दचराय च गर्भदेशे न्यसेद्दस्त्रं नमः श्यामतराय च नमो भोगिस्त्रजे नित्यं यमं स्तनयुगे न्यसेत् कृत्तिकां हृदये नमस्तौलप्रियाय च रोहिणीं भावगे धस्ते नमस्ते खड्गधारिणे मृगं निषद्वामहस्ते त्रिदण्डोल्लसिताय च कक्षोर्ध्वभावगे द्रौद्रं नमो वै बाणधारिणे पुनर्वसो मूर्धौ नमो वै चापधारिणे तिष्यं न्यसेदक्षबाहौ नमस्ते हरमन्यवे सार्पं न्यसेद्वामबाहौ चोग्रचापायते नमः मघां विभावयेत् कण्ठे नमस्ते भस्मधारिणे मुखे न्यसेद्भगश्च नमः क्रूरग्रहाय च भावयेद्दक्षिणासायाम् अर्यमाणश्च योगिने भावयेद्वामनासायां हस्तर्क्ष्यं धारिणे नमः त्वाष्ट्रं न्यसेद्दक्षकर्णे कृसन्रान्न प्रियायते स्वातिं न्यसेद्वामकर्णे नमो ब्रह्ममयायते विशाखां च दक्षनेत्रे नमस्ते ज्ञानदृष्टये मैत्रं न्यसेद्वामनेत्रे नमोऽन्धलोचनायते शाक्रं न्यसेच्च शिरसि नमः संवर्तकाय च विष्कुम्भं भावयेच्छीर्षे सन्धौ कालायते नमः प्रीतियोगं भ्रुवोः सन्धौ महामन्दव नमोऽस्तु ते नेत्रयोः सन्धा वायुस्मद्योगं भीष्मायते नमः सौभाग्यं भावयेन्नासा सन्धौ फलाशनाय च शोभनं भावयेत् कर्णे सन्धौ पिण्यात्मने नमः नमः कृष्णयाति गण्डं हनुसन्धौ विभावयेत् नमो निर्मांसदेहाय सुकर्माणं शिरोधरे धृतिं न्यसेद्दक्षबाहौ पृष्ठे छायासुताय च तनमूलसन्धौ शूलं च न्यसेदुग्रायते नमः तत्कूर्परे न्यसेद्गण्डे नित्यानन्दायते नमः वृद्धिं तनमणिवन्दे च
कालज्ञाय नमो न्यसेत् ध्रुवं तदङ्गुलीमूलसन्धौ कृष्णाय ते नमः व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च हर्षणं तन्मूलसन्धौ भूतसन्तापिने नमः तत्कूर्परे न्यसेद्वज्रं सानन्दाय नमोऽस्तु ते सिद्धिं तन्मणिबन्धे च न्यसेत् कालाग्नये नमः व्यतिपातं काराग्रेषु न्यसेत् कालकृते नमः वरीयांसं दक्ष्यपार्श्व सन्धौ कालात्मने नमः परिघं भावयेद्वाम पार्श्वसन्धौ नमोऽस्तु ते न्यसेदक्षोद्रुसन्धौ च शिवं वैकालसाक्षिणे तज्जानं भावयेत् सिद्धिं महादेहाय ते नमः साध्यं न्यसेच्च तद्गुल्फ सन्धौ घोराय ते नमः न्यसेत् तदङ्गुलीसन्धौ शुभं रौद्राय ते नमः न्यसेद्वामारुसन्धौ च शुक्लकालविदे नमः ब्रह्मयोगं च तज्जानो न्यसेत् तद्योगिने नमः ऐन्द्रं तद्गुल्फसन्धौ च योगाधीशाय ते नमः न्यसेत् तदङ्गुलीसन्धौ नमो भव्याय वैद्रिते चर्मणि भवकर्णं भावयेद्जने नमः बालवं भावयेद्रक्ते संहारक नमोऽस्तु ते कौलवं भावयेद्रस्नि नमस्ते सर्वभक्षिणे तैत्तिलं भावये नमसि आसमान सप्रियाय ते गरं न्यसेद्वपायां च सर्वग्रासाय ते नमः न्यसेद्वणिजं मज्जायां सर्वान्तक नमोऽस्तु ते वीर्ये विभावये द्विष्टिं नमोऽन्यमन्युग्रतेजसे रुद्रमित्र पितृवसु वारिण्येताश्च पञ्च च मुहूर्ताश्च दक्षपाद नखेषु भावये नमः खगेशाय च खस्थाय खेचराय स्वरूपिणे पुरुहोत शतमखे विश्ववेधो विधुस्तथा मुहूर्ताश्च वामपाद नखेषु भावये नमः सत्यव्रताय सत्याय नित्यसत्याय ते नमः सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते वह्निनक्तं चरश्चैव वरुणार्य मनोयनकान् मुहूर्ताश्च दक्षहस्त नखेषु भावये नमः लग्नोदयाय दीर्घाय मार्गिणे दक्षदृष्टये वक्राय चातिक्रूराय नमस्ते वामदृष्टये वामहस्तनखेष्वन्त्य वर्णेशाय नमोऽस्तु ते ग्रीषार्णि बुध्न्यपूषाज अस्पद्रश्चाश्च भावयेत् राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते चियमाग्नि चान्द्रिदितिवज विधातृश्च विभावयेत् ऊर्ध्वहस्त दक्षनखेस् त्वत्यकालाय ते नमः तुलोच्चस्थाय सौम्याय नक्रकुम्भग्रहाय च समीरत्वस्तजीवाश्च विष्णुतिग्मधृतिन्यसेत् ऊर्ध्ववामहस्तनखे शून्यग्रहनिवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च रविवारं ललाटे च न्यसेद् भीमदृशे नमः सोमवारं न्यसेदास्ये नमो मृतप्रियाय च भौमवारं न्यसेत्वास्ते नमो ब्रह्मस्वरूपिणे मेढ्रं न्यसेत् सोमवारं नमो जीवस्वरूपिणे वृषणे गुरुवारं च नमो मंत्रस्वरूपिणे भृगुवारं मलद्वारे नमः प्रलयकारिणे पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते घटिका निषेध केशेषु नमस्ते सूक्ष्मरूपिणे कालरूपिन्नमस्तेस्तु सर्वपापप्रणाशकः त्रिपुरस्य वदार्थायं शम्भुजाताय ते नमः नमः कालशरीराय कालानुन्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादि महाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दातारं सर्वभव्यानां भक्तानामभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं
कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं अकालमृत्युहरणमपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दुर्निरीक्ष्य स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालस्य वशगाः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवतां चण्डीशो रुद्रडाकिन्याक्रान्तं चण्डीश उच्यते विद्युदाक्कलितो नद्यां समारूढो रसाधिपः चण्डीश शुकसंयुक्तो जिह्वया ललितः पुनः शतजास्तमसि शोभि स्थिरात्मा विद्युतायुतः नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः यः पठे शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्योर्भयं नैव शतवर्षावधिप्रिये ज्वराः सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुकाः दिवासौरिं स्मरेत्रात्रौ महाकालं यजन पठेत् जन्मर्क्षे च यदा शौरिर्जपेदेतत्सहस्रकं वेदगे वामवेदे वा जपेदर्धसहस्रकं द्वितीये द्वादशे मन्दे तनौ वाचाष्टमेऽपि वा तद्दद्राशौ भवेद्यावत् पठेत्तावद्दिनावधि चतुर्थे दशमे वापि सप्तमे नौ पञ्चमे गोचरे जन्मलग्नेशे दशाश्वन्तर्दशासु च गुरुलाघवाज्ञेनेन पठेदावृत्तिसङ्ख्यया शतमेकं त्रयमुवाथ शतयुग्मं कदाचन आपदस्तस्य नश्यन्ति पापानि च जयं भवेत् महाकाललये पीठे यत्तवास्जलसन्निधौ पुण्यक्षेत्रे त्वमूले तैलकुम्भाग्रतो गृहे नियमेनेक्तभोक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं परं स्वस्त्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधं कालक्रमेण कथितं न्यासक्रमसमन्वितं प्रातः काले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं नाग्नितो न जलाद्वायोर्देशे देशान्तरेऽथवा नाकाले मरणं तेषां नापमृत्यो भयं भवेत् आयुर्वर्षशतं साग्रं भवन्ति चिरजीविनः नातः परतरं स्तोत्रं शनितुष्टिकरं महत् शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मानो हतं कथनीयं महादेवी नैवा भक्तस्य कश्चित्। ॐ महाकाल शनि मृत्युञ्जयाय नमः। नीलाद्रिशोभाञ्चितदिव्यमूर्तिः खड्गोत्रिदण्डे शरचापहस्तः शम्भुर्महाकाल शनिः पुरारिर्जयत्यशेषासुरनाशकारी मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्दितां पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारकम् अल्पमृत्यो विनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं तव मूर्तिप्रभेदस्य महाकालस्य साम्प्रतं शनेर्मृत्युञ्जयस्तोत्रं ब्रूहि मे नेत्रजन्मनः अकालमृत्युहरणम् अपमृत्युनिवारणं शनिमन्त्रप्रभेदाय तैर्युक्तं यत्स्तवं शुभं प्रतिनाम चतुर्यन्तं नमोऽन्तं मनुनायुतं श्रीशङ्कर उवाच
नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जयस्तोत्रं प्रवक्ष्यामि तवाधुना सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकरणं आयुर्वृद्धिकरं नृणां यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वयतन्त्रेषु तच्छृणुस्व महेश्वरी ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् महोग्रं मूर्ध्नि विन्यस्य मुखे वैवस्वतं न्यसेत् गले तु विन्यसेन् मन्दं बाह्वोर्महाग्रं न्यसेत् हृदि न्यसेन्महाकालं गुह्ये कृशतनुं न्यसेत् जान्वों तोडुचरं न्यस्य पादयोस्तु शनैश्चरम् एवं न्यासविधि कृत्वा पश्चात् कालात्मनः शनेः न्यासं ध्यानं प्रवक्ष्यामि तनौ शार्वा पठेन्नरः कल्पादियुगभेदाश्च कराङ्गन्यासरूपिणः कालात्मनो न्यसेर्गात्रे मृत्युञ्जय नमोऽस्तु ते मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः भावयेत् प्रभवाद्यब्दान् शीर्षे कालजिते नमः नमस्ते नित्यसेव्याय विन्यसेदयने भ्रुवो सौरगे च नमस्तेस्तु गण्डयोर्विन्यसेत्तदून् श्रावणं भागेत् दक्षिणोर्नमः कृष्णनिभाय च महोग्राय नमो भाद्रं तथा श्रवणयोर्न्यसेत् नमो वै दुर्निरीक्ष्याय चाश्विनं विन्यसेन्मुखे नमो नीलमयूखाय ग्रीवायां कार्तिकं न्यसेत् मार्गशीर्षन्यसेद् बाह्वोर्महारौद्राय ते नमः ऊर्ध्वलोकनिवासाय पौषं तु हृदये न्यसेत् नमः कालप्रबोधाय माघं वै चोदरे न्यसेत् मन्दगाय नमो मेढे न्यसेद्वार्फाल्गुनं तथा ऊर्वोन्यसेच्चैत्रमासं नमः शिवोष्वभावश्च वैशाखं विन्यसेन्ज्वान्वोर्नमः संवर्तकाय च जङ्घयोर्भावये ज्येष्ठं भैरवाय नमस्तथा आषाढं पाद्योश्चैव शनगे च नमस्तथा कृष्णपक्षं च क्रूराय नमः आपादमस्तके न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च नयसेन्मूलं पादयोश्च ग्रहाय शनगे नमः नमः सर्वजिते चैव तोयं सर्वाङ्गुलौ न्यसेत् न्यसेद्गुल्फद्वगे विश्वं नमः शुष्कतराय च विष्णुभं भावगे जङ्घो भगे शिष्टतमायते जानुद्वये धनिष्ठां च न्यसेत् कृष्णरुचे नमः ऊरोद्वये वरुणार्न्यसेत् कालभृते नमः पूर्वभाद्रं न्यसेन्मेढे जटाजूटधराय च पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा रेवतीं च न्यसेन्नाभो नमो मन्दचराय च गर्भदेशे न्यसेद्दस्त्रं नमः श्यामतराय च नमो भोगिस्त्रजे नित्यं यमं स्तनयुगे न्यसेत् कृत्तिकां हृदये नमस्तौलप्रियाय च रोहिणीं भावगे धस्ते नमस्ते खड्गधारिणे मृगं निसद्वामहस्ते त्रिदण्डोल्लसिताय च कक्षोर्ध्वभावगे द्रौद्रं नमो वै बाणधारिणे पुनर्वसो मूर्धौ नमो वै चापधारिणे तिष्यं न्यसेद्दक्षबाहौ नमस्ते हरमन्यवे सार्पं न्यसेद्वामबाहौ चोग्रचापायते नमः मघाम्बिभावयेत् कण्ठे नमस्ते भस्मधारिणे मुखे न्यसेद्भगश्च नमः क्रूरग्रहाय च भावयेद्दक्षिणासायाम् अर्यमाणश्च योगिने भावयेद्वामनासायां हस्तर्क्ष्यं धारिणे नमः त्वाष्ट्रं न्यसेद्दक्षकर्णे कृसन्रान्न प्रियायते स्वातिं न्यसेद्वामकर्णे नमो ब्रह्ममयायते विशाखां च दक्षनेत्रे नमस्ते ज्ञानदृष्टये मैत्रं न्यसेद्वामनेत्रे नमोऽन्धलोचनायते
शाक्रम्यसेच्च शिरसि नमः संवर्तकाय च विष्कुंभं भावयेच्छीर्षे संधौ कालाय ते नमः प्रीति योगं भ्रुवोः संधौ महामन्दं नमोऽस्तु ते नेत्रयोः संधा वायुस्मद्योगं भीष्माय ते नमः सौभाग्यं भावयेन्नासा संधौ फलाशनाय च शोभनं भावयेत् कर्णे संधौ पिण्यात्मने नमः नमः कृष्णयातिगण्डं हनुसन्धौ विभावयेत् नमो निर्मांसदेहाय सुकर्माणं शिरोधरे धृतिं न्यसेद्दक्षबाहौ पृष्ठे छायासुताय च तनमूलसन्धौ शूलं च न्यसेदुग्राय ते नमः तत्कूर्परे न्यसेद्गण्डे नित्यानन्दाय ते नमः वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत् ध्रुवं तदङ्गुलीमूलसन्धौ कृष्णाय ते नमः व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च हर्षणं तन्मूलसन्धौ भूतसन्तापिने नमः तत्कूर्परे न्यसेद्वज्रं सानन्दाय नमोऽस्तु ते सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः व्यतिपातं काराग्रेषु न्यसेत्कालकृते नमः वरीयांसं दक्षपार्श्व संधौ कालात्मने नमः परिघं भावयेद्वाम पार्श्वसन्धौ नमोऽस्तु ते न्यसेदक्षोद्रुसन्धौ च शिवं वैकालसाक्षिणे तज्जानं भावयेत् सिद्धिं महादेहाय ते नमः साध्यं न्यसेच्च तद्गुल्फ संधौ घोराय ते नमः न्यसेत्तदङ्गुलीसन्धौ शुभं रौद्राय ते नमः न्यसेद्वामारुसन्धौ च शुक्लकालविदे नमः ब्रह्मयोगं च तज्जानो न्यसेत्तद्योगिने नमः ऐन्द्रं तद्गुल्फसन्धौ च योगाधीशाय ते नमः न्यसेत्तदङ्गुलीसन्धौ नमो भव्याय वैद्रिति चर्मणि भवकर्णं भावयेद्जने नमः बालवं भावयेद्रक्ते संहारक नमोऽस्तु ते कौलवं भावयेद्रस्नि नमस्ते सर्वभक्षिणे तैत्तिलं भावये नमसि आसमान सप्रियाय ते गरं न्यसेद्वपायां च सर्वग्रासाय ते नमः न्यसेद्वणिजं मज्जायां सर्वान्तक नमोऽस्तु ते वीर्ये विभावये द्विष्टिं नमोऽन्यमन्युग्रतेजसे रुद्रमित्र पितृवसु वारिण्येताश्च पञ्च च मुहूर्ताश्च दक्षपाद नखेषु भावये नमः खगेशाय च खस्थाय खेचराय स्वरूपिणे पुरुहूत शतमखे विश्ववेधो विधुस्तथा मुहूर्ताश्च वामपाद नखेषु भावये नमः सत्यव्रताय सत्याय नित्यसत्याय ते नमः सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते वह्निनक्तं चरश्चैव वरुणार्य मनोयनकान् मुहूर्ताश्च दक्षहस्त नखेषु भावये नमः लग्नोदयाय दीर्घाय मार्गिणे दक्षदृष्टये वक्राय चातिक्रूराय नमस्ते वामदृष्टये वामहस्तनखेष्वन्त्य वर्णेशाय नमोऽस्तु ते गिरिशार्णी बुध्न्यपूषाज अस्पद्रश्चाश्च भावयेत् राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते चियमाग्नि चान्द्रिदितिवज विधातृश्च विभावयेत् ऊर्ध्वहस्त दक्षनखेस् त्वत्यकालाय ते नमः तुलोच्चस्थाय सौम्याय नक्रकुम्भग्रहाय च समीरत्वस्तजीवाश्च विष्णुतिग्मधृतिन्यसेत् ऊर्ध्ववामहस्तनखे शून्यग्रहनिवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च रविवारं ललाटे च न्यसेद्भीमदृशे नमः सोमवारं न्यसेदास्ये नमो मृतप्रियाय च भौमवारं न्यसेत्वास्ते नमो ब्रह्मस्वरूपिणे मेढ्रं न्यसेत् सोमवारं नमो जीवस्वरूपिणे वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे भृगुवारं मलद्वारे
नमः प्रलयकारिणे पादयोः शनिवारं च निर्मांसाय नमोस्तुते घटिका निषेध केशेषु नमस्ते सूक्ष्मरूपिणे कालरूपिन् नमस्तेस्तु सर्वपाप प्रणाशकः त्रिपुरस्य वदार्थाय शंभुजाताय ते नमः नमः कालशरीराय कालानून्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादि महाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दातारं सर्वभव्यानां भक्तानामभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं अकालमृत्युहरणमपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दुर्निरीक्ष स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालस्य वशगाः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवता चण्डीशो रुद्रडाकिन्याक्रान्तं चण्डीश उच्यते विद्युदाक्कलितो नद्यां समारूढो रसाधिपः चण्डीश शुकसंयुक्तो जिह्वया ललितः पुनः शतजास्तमसि शोभि स्थिरात्मा विद्युतायुतः नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः यः पठे शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्योर्भयं नैव शतवर्षावधिप्रिये ज्वराः सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुकाः दिवासौरिं स्मरेत्रात्रौ महाकालं यजन पठेत् जन्मर्क्षे च यदा शौरिर्जपेदेतस्सहस्रकं वेदगैवामवेदेवा जपेदर्धसहस्रकं द्वितीये द्वादशे मन्दे तनौ वाचाष्टमेऽपि वा तद्दद्राशौ भवेद्यावत् पठेत्तावद्दिनावधि चतुर्थे दशमे वापि सप्तमे नौ पञ्चमे गोचरे जन्मलग्नेशे दशाश्वन्तर्दशासु च गुरुलाघवाज्ञेनेन पठेदावृत्तिसङ्ख्यया शतमेकं त्रयमवाथ शतयुग्मं कदाचन आपदस्तस्य नश्यन्ति पापानि च जयं भवेत् महाकाललये पीठे यत्तवास्जलसन्निधौ पुण्यक्षेत्रे त्वमूले तैलकुम्भाग्रतो गृहे नियमेनेक्तभोक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं परं स्वस्त्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधां कालक्रमेण कथितं न्यासक्रमसमन्वितं प्रातः काले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं नाग्नितो न जलाद्वायोर्देशे देशान्तरेऽथवा नाकाले मरणं तेषां नापमृत्यो भयं भवेत् आयुर्वर्षशतं साग्रं भवन्ति चिरजीविनः नातः परतरं स्तोत्रं शनितुष्टिकरं महत् शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मानो हतं कथनीयं महादेवी नैवा भक्तस्य कश्चित्।